भद्रं पश्येमाक्षभृजत्रः तरङ्गैरुष्टुभागं तनवे व्यशेमदेवहितं यदायुः स्वस्न इन्द्रावर्धस्रवाः स्वस्न पूजा विश्ववेदाः स्वस्नस्तारक्षोरिष्णेमि स्वस्न बृहस्पतिर्दधातु ॐ शां निशां दिः सहस्रेरुदावृतः दात्राक्षस्सहस्रपाद् स्वभूमिं स्वदा वृत्वा अत्तिष्ठद्दशाङ्गुलं पुरुषे वेदकं सर्वं यद्भूतं यच्छभव्यं पुरामृतस्वशेषानः शरण्येनातिरोहति वेदावानस्य महिमा अतोऽध्यायागुस्तपुरुदः आरोस्य विश्वभूतानि कृपारस्यामृतं दिवे कृपावरैः आरोप्यहात्मनः ततो विश्वङ्गक्रामरो आसनानसने अपि स्मागत विराजो अधिपूरजः सधातोऽध्यरिसमतन्वर वसन्तस्याधीराद्यं ग्रीष्मयत्नस्तरद्भिः सप्तास्यादन्वर्जयः त्रिसप्तसमिरकृताः देवायुद्युद्यं तन्वानाः अबद्धन् वरसं वशं तं यज्ञं वरशु प्रोक्षन्नो पुरुषं झारमग्रदः तेन देवाजयन्त साध्याक्षय तस्मादिज्ञाः सर्वतः अरस्सामारुज्ञरे चन्दागुरुजस्मादु यदस्मा मुखमासेरु बाहुराधिन्यकृतः ऊरुररसगद्वयस्यः तद्भ्यागं शूद्रो अजागिरः चन्नो आरिचवन्नं तमतस्तु भारे सर्वाणि रूपाणि विचिच्चरेरहर्नामानि कृत्वा अभिवदनदास्ते दातापुरस्ताद्यमुराजहार शक्रप्रभिद्वाम्रचिरस्रस्तमेवं विद्वान् अमृतः भवति नान्यपन्दा विद्यते गिनाय प्रजापतिर्चितगर्भे अन्तः अजायमानो बहुधा विजायते तच्छरीराप्रजानन्दियोनं मरीचीनामरविच्छन्ति वेरदः यो देवेभ्यादपरि यो देवादाम्बुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये अर्चं ब्राह्मं जनयन्तः देवाग्रेतपुरुन्नु यस्वैवं ब्राह्मणो विद्यारु तस्य देवादनवरे हीर्चदे लक्ष्मे तपत्न्योः अहोरात्रे पार्श्वे नक्षत्राणरूपम् अश्विनौ व्याप्तम् इष्टं मनिशान अमुं मनिशान सर्वं मनिशान तत्संयो रावृणीमहे गातुमज्ञापरये देवे स्वस्तिरस्नः स्वस्तिर्मानयेभ्यः ऊर्ध्वञ्जगादिवेदं तन्नोऽस्तुद्भवरे सञ्चरस्परि ॐ शां निस्सान्निस्सान्निस्सान्दे ॐ नमोऽस्तु सर्पेभ्यो एके च पृथिवी मनो ये अन्तरिक्षय दिविरेभ्यः सर्पेभ्यो नमः नमोऽस्तु सर्पेभ्यो एके च पृथिवी मनो ये अन्तरिक्षय दिविरेभ्यः सर्पेभ्यो नमः हर हर महादेव शम्भो शङ्कर।